भगवते वासुदेवाय। दशम स्कंदगी अध्याय 39 फाउसी 14 अध्याय 5 मसीबु करी कौगेदा श्रीमद् भागवत की मनुंदा याउबा श्री गोविंदना मनाय ब्रज गोपिका सिंह कुनमकुलो ने सुमारेगा रासलीला रास हाइसे मसीबु रास कौ अदुना मसक्तगी अमतंग लखुपताब्दा भगवान ताक्तिकी हे ब्रज गोपिका सा कृष्ण आइबु निंगे हरबदे आई मफमदा नुसीना निंगु अदुगा करिगुंबा अपांबा अमरि थंगन अपांबा याउदन कृष्ण आइबु नुसियु अदोरदिना आइनि पेने पेली मसिना यामना संब पाउता मरमसिना पंचाध्याय सी ममिंग ब्रज विश्वसिंह तापी गुरु सिंह श्री कृष्ण की पंच प्राण ने हवा भाव के मुंगे लुदिलु से मसिना मरोरे विश्वसिंह तारी से मसिन मरमसिना श्री कृष्ण की लीला पुनम सूने याउबा पोपटेगिना द्वारका खंड फाउदा दशम स्कंद दगी हौरे मसे भाव के मनुंदा भक्त रसगी सिंहना पुनमना पामनरिबा दशम स्कंदनी अध्याय 5 से वैश्व सिंहना मतम पुनमक्ता थमोगी ललोइना थमबिगदब होई अध्याय 19 सूर्य ओम नमो भगवते वासुदेवाय चतुर्विंशोऽध्याय शिशुवासु एकरादिव्याचायां गोपाला जडगोगुषु अनिवेद्यके प्रयुक्ति सुआवनं ततो स्नात्वा सर्वपितां देवा पशुपतिं विभुं अनसानि विद्यादेवीं शून्यी पति अम्बिकां गावो हिरण्यावासां श्रीमधुमब्धा मनादिता ब्राह्मणेभ्यो सर्वे देवो नु प्रियतामिति ऊषु सरस्वती तीरे जलं प्रविशोद्धीतव्रता रजनीतां महाभागा नरसूकादयो कश्चिन् महान् हितास्मिन् विपिनो अति बुभुक्षिता जलशयान् अटोनन्दो शयानमु पूरोग्रसित चुचुचुरो सैनाग्रस्तो कृष्णो महावनान् सर्पो मां ग्रसितेताटो प्रपन्नं परिपां मोचनं तेषु साक्षान्नितं सूता गोपाला सशोचितो प्रस्तोति स्वाभिभ्रांतो सर्पै विबुध्य रुन्मूलुकै अलाते दज्यमानोऽपि नामञ्चत् दुर्मङ्गमो तमोपनिषत् पापा पदातेभ्यो भगवान् शरणां पति सो वै भगवतो प्रिय श्रीमत् पादस्पर्शना शुभभेदे सर्वा पुरोहितारूपं विद्याधरम् अर्चितम् तमस्वी ऋषिकेशो प्रणतं समुपस्थितं देदीप्यमानेन भूषा पुरुषं ह्यमालिनां को भवान् पर्यालस्वारोचते अद्भुतदर्शनो कथं चूषितमानौ सुगतिं प्रवितां सर्ववासो अहं विद्याधरो गते सुदर्शनो इति श्रुतो इति श्रिया सुरभूपैत्याभिमानो अचरन् दिशा ऋषिन् विरूपान् अंगिरसो प्रासं रूपदर्शिता तेरे मां प्रावितो योनिं प्रलब्धै श्रेणोपाप्तना सापो मे अनुग्रहै कृतकृत्यं करुणादभिधेयं लोकगुरुणा पदाशिष्टो हठाशुभः तन्तानीव भवति तानां प्रपन्नानां भयापहम् अपि शेषापनिर्मुक्तो पादस्पर्शादिमोहनं प्रपन्नो श्रीमहायोगिन् महापुरुषधत्पति अनुग्रहानिव मे देवो सर्वलोकेश्वरः ब्रह्मदान्धीमुक्तोऽयं समस्ते छूटदर्शना जन्नां जनादे सोटन्याममनुनिव सद्यो पुनादिते भूयस्तो सृष्टा पराहिते इत्यानुज्ञाच्यो दशार्हं परिक्रम्याभिवन्दसो सुदर्शनो दिवो ख्यातो कृष्णासो मोचिता यस्मिकृशेश्वरात्मान् वैवं व्रजगोषुरो विस्मितचेत समस्तता साप्यो तस्मिन् नियमं पुनर्व्रजं निर्वादुष्टं कथयन्त आदृता कश्चिद्दशो गोविंदो रामचाद्भूतविक्रमं विजृहुर्तुर्वनेराट्रां मध्यो ब्रजोशिराम् उपगीयमानोल्लितं स्त्रीप्रदर्शनैः भरतसौरिदोषणं कृतोतानुलप्तो ग्रासिनो वृजि अम्बरौ निशामकमानन्त्यादि दिशोपराधितं मल्लिका गन्धमताभिदृष्टं कुमुदवो महाभाविना जगार सर्वभूतानां मनसन्धि मंगलम तौ कल्पयन्तौ जुगपत्
स्वरकन्दरामर्षितं गोप्यन्तर्गीतमाखिन्यं मुषिता नाविबन्धवत् संसेव दुकुलमात्मानवसेव सत्संग तथा एवं विकीयतो स्वैरं घाटो संप्रभन् संघसुरिति ख्यातो धनदादा सर्वविहार तयोर्निरीक्षितो राजन् सन्नाथो प्रमदाजहं क्रोशन्तं कालयामासु दिशति चिरशङ्कितः क्रोशन्तं कृष्णरामेति विलिख्यो सुपरिग्रहं तथा गा दशनाग्रस्ता भ्रातरं चावलञ्चिता माँ विष्णुवर्षभयादुरावो सलसोतरस्विनौ आसेदातुस्तंतरसा तरितो गुजकाननम् सोभिख्योताम्न प्राप्तो कालमृत्यु युवो दिशिजोस्ति जनमुर्हो पाद्रवज्जित बीतेस्या तमन्नामाधवो गोविन्दो जजत्रो सुधावति जीषु सशिरति संतस्थौ वैद्यरक्षणस्तिवो बला अभिजोरो विवादयोश्यस्ते शुद्रात्मनो झारो मुस्तिनैवाङ्गो सह चूरामणिं विभु संघचूरं निवादयं मणिमादाय भास्वरम् अग्रयारात्रितो पैसन्तिनन्तु जोषितां तिस्मद्भागवती महापुराणपंचमयासिक्यां दशमस्कन्धे शङ्खचूरवधो नाम चतुर्त्रिंशज्जायु दारः गुणकृष्णानंद बले हरि बोल हरि बोल। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। हे नाथ नारायण वासुदेवा। हे नाथ नारायण वासुदेवा। भवति वासुवान पंचत्रिंशज्जायु शिशुवासु गोप्यो कृष्णे बने जाते तमनुग्रहतीरसु कृष्णलीला प्रगायन्तु निन्यज्युर्वासरन् गोप्योषु भावनाभूतवासयो प्रतिकल्पो द्वारिशं कोमलो अङ्गुलपेयुपरागं गोप्यो ईरयो जत्रो मुकुन्द व्योमनामानिता सिद्धे विमोहिता उपसजलज्जा काममार्ग काममार्ग समर्पितचित्ता कसमलं दुजुरा पश्विता नीतिलज्जा हन्तु चित्रमाल्या सुस्नियतं हरा हासुगुरसी स्थिरविद्युत् नन्दनसूनुरमर्थ अर्थानां नर्मदोति पूजितवेणु बृन्दसो ब्रजवेशा बीसा मृगा भानु यज्ञाचिरसोवरा दंतकस्तकबला धर्ना निर्धिता लिखी चित्रनिवास भरिणस्तव धातुरा सयबंदर परिरंबनो बिरति के से पलंबा सुगिया साहति जत्रो मुकुंदो तर्हि सन्मार सहित वै तर्पार अब्दरो नीलितम श्रीह नीव भीमात्र पुण्या प्रेमा भीत भुजा अस्तिमितापो अनुसरी समनु बनिता आदि पुरुषो ईवा चलभी वनसरोगी तथेषु चरन्ति वेणु भवन्ति गासो सदाहि वनता सबोआत्मनि विष्णुं व्याजन्तो हि पुष्पफलाढ्यः प्रणतबीततापा मधुराया प्रेमश्च बभ्रिषु स्म दर्शनीया किल गोपनमालाढे गन्धतुलसीमरन्धै अलिकुलैरवगीतमाला सवारिभिर्दलिसनिपेनु सरसी संगस्य हंगाचारुणि द्युतिषु येता
हरिमुपासेते जतिष्ठा मीतदोषोदितमुषु सबलो गतविलाससानुषु खीतिभुजो भृदिव्या हर्षन्ययि वेणुरवेणुजातसु पारमसि विश्वं महदीतक्रमसङ्गितो मदनुग्रहो गर्जति मेघा श्रीरमगर्भसुमनोभिसायाचो विदधत् पत्रं विविधगोपचरणेषु विदग्धो वीणुवाद्यो उरुदा निसख्या तपसूता सती गदाधरबिम्बे दत्तवेणुरनं सुरजाति सबनदुस्थल उपधर्य सूर्यसा कवय आनतासित्यां कर्मणां मयूरनिशित तत्त्वा निजपरारजलधै जवनील संकुतै लाल ब्रजबभू समभयं खुरशेदं वर्ष्माधिज्ञाकराजिबीनुगि व्रतीतेनो वयं सविलासविखनार्पित मनोभिलाभ्येगा कुजगतिङ्गमितानो विरामकश्लेनो कवयो वसनं मणिमया मणिधरो कश्चिरागनगामालया दैतगन्धतुलस्या प्रणयिनोऽनुसरिषु कटांसे पक्षिपन् भूज गानजत्रु वनिता वेणु कवरतिगुणा कृष्णमन्नतो कृष्णभीष्मा गुणनामरु गञ्जो हरिण्या गोपिका इव विमुक्तविहासा कुण्डडाम कृतभूषा कवेरु गोपगोपजमुनालया ननशून्यरहि तावद्वत्सो नर्मदो प्रणयनां विजहारो नन्दवायुर्वापत्यो बद्रं मार्यन्मलया दस्पर्शनेनो बन्दीनस्तमुपदेवगणानु वारिशबलिभिः वत्सलो ब्रजगवां तातो बन्द्यानासोपथि वृद्धै कृष्णाभिमानो विरज्याखिलवेणुनारुविकीर्ति उत्सवं समचारी दृशीनामसु खूरजनसूदितसु दित् सैति श्रीराशिषो एवं देवकी दधरा भूरराजो मदविघूर्णितलोचनो ईश्वरमादो श्रीधिजं वनमाली भद्रपाण्डुसूनो जरूमृगं मृगयं कनककुण्डलालेक्षा द्रौपदी वरराज विहारो स्वापि निवां भीष्मोदीनन्ते यमुदितभक्तो उपकाति दुरन्तमोचन् गवां दीनतापं शिशुगवासो एवं बृहस्पयो राजन् कृशीलानुगायन्ति रेमीरे यशूतच्चिन्तन नमस्कार महोदयाः इति स्मद्भारतमाप्रापारं वैयासिकां दशमस्कन्धे वृन्दावन क्रीडायां गोपिका जुगलगीतं नामोपनिषदध्याय स्मद्रारः गोपिकानन्द हरिबोल हरिबोलो। ओम नमो भगवते वासुदेवाय सत्यं सज्जायो सुवासो अथो जन्यागता गोष्ठादिशो विश्वभान् विश्ववासुरो महिं महाकौरवाय कंपयन् क्षुरविघटा धवमानाखरतरो पदासो विघ्नहि उद्यमपुष्पं विप्राणि विषाग्रेणोतो धरं किञ्चित् किञ्चित् समर्पित्यो मुदयन् समलोचनो जैसो निराहारितीनांगो निष्ठुरेण गवांगुना परंत्याकालया गर्भा समन्तिषो भयेन वै निवसन्ति खलानैस्यो अदेशो शोकुलस्य चलहङ्कया तीक्ष्णसिंहनाभगोपा गोप्यासु तत्रसु पशवो दद्रुर्भीता राजन् सन्ति गोकुलं कृष्णकृष्णेति ते सर्वे गोविन्दो शरणं जजो भवानपि तद्विको गोकुलं भयविद्युतं मयि वैष्णवीशेति गवानेषु विशासुरमुपाहरे गोपाले पशुविनिन्दा दैत्यसे किमशतमयि बलदर्पोहां दुष्टानां तद्विधानां दुरात्मनां इत्यास्फोटच्युतवियुतं तत् शब्देन कोपयन् सङ्ख्युरसे भुजा भोगं प्रसर्ज व्यवसितो हरि स्वप्यावगं कोपितो अवनिष्ठो पुरेण वीर्ण्यमृतम् उत्पद्यो तद्भ्रमणेन क्रुद्धो कृष्णमुपाद्रवत् अग्रण्या सलिविशाग्रा स्तब्धासि बलोचन कटक्षीपपिरकेहि तूर्णविद्रविनजथा वीत्वा सङ्गस्रोतं वा असदोषपदानि
प्रतापेख्याय भावान् गजा प्रतिक्षणं जरा सो अभिविद्यो भगवान् भगवता पूर्णोठाय उत्तरमो आपतत् अस्निग्धवासायो निःसत्वाय क्रोधमूर्जिता तमापततं शून्यर्गिध्यो सिंहायो पदो समारोप्यो मारोप्यो भूतले निष्क्रियामाशु मद्राजन्नम्बरं कृत्वा विषाणेनो जघानो सोपतत् असिन्नन्मुत्तसुकृत् समर्पायसन् क्षिपञ्चोपदान अवस्थितो तेक्षण जगामकिशं निजेठो खयं पुष्पैकीरन्तो हरे निमीरेश्वरा एवं कुटुम्बसहिनं हित्वा श्रूयमाण स्वादिभिः विवेशो गोष्ठं मस्कलो गोपीनां नयनोत्सव अरिष्टे नीते दैत्ये कृष्णनाद्भुतकर्मणा कंसारयामथो भावान्नादो देवदर्शन यशोदाया सुतां कन्यां देवक्यां कृष्णमेव रामन्तोरीना पुत्रो वसुदेवेन बिभ्यता अन्यस्तौ समितो नन्देषु अद्याभ्याङ्के पुरुषाहता निसंयोतर्भोजवतीं कोपार्पसलितेन्द्रिय निशातं समावेशो वसुदेवादिगांसया निधारितो नाडेन तत्सुतो मृतुमात्मनो ज्ञात्वा लोमये पार्श्वै बद्धो शवो वर्जया प्रजाते तु देवव्रजो कंसो आवासि मेदिनां प्रेमयामास सैन्यतां भवतारां केशवो ततो विष्णुवचानुर्भृतो लुखलादिकन् आमारितास्ते प्रांशो समाहूयान् भोजरा भो निसंज्ञापते शान्तानुमसाधिजौ नन्दव्रजे कीलासमास्ते श्रुतावानकदुन्दुभे रामकृष्ण ततो मध्यामृतो किलो निदर्शिता गव्यामिहो सम्प्राप्तो हन्यतां मललीलया मञ्चाक्रीडन्तां विविधा मलरङ्गविहृता पौरा जनपदा सर्वे पश्यन्तो शैरसंयुतं महामात्रोतया भद्रो रङ्गलीलाभनिद्रवं दीपुकोलया पीरो जयितेनो ममाहितौ आरभ्यतां धनुर्जांसो वेशन्यां तथाविधि विशन्तो धनुर्मेधान् भूतिरन्ताचमीदृशे इत्यज्ञापितुर्याहुयो जलपुङ्गमं गृहीत्वापानिं तरुचक्रमुवाचः भोवो दानवते मध्यं क्रियतां मततां च नन्यततो हितसमो विद्यते भोजयदृशिषु अधस्वामेषु कार्यगौरवमाधवं दशञ्जा विश्वमासितो स्वर्था मध्यागमाद्विभो गत्सो नन्व्रजङ्गतो सुतानानुजन्वि आशाते यैवाहेनो रथेनायो मासिरम् निःशिष्टो किलो मृत्युदेवैकुण्ठ संसमये तवानहंसा पृष्ठै नन्दध्यै सभ्योपायने घाटयित्वायवानितो कालकल्पेन हस्तिना यदि मृष्टौ ततो मल्लै आते विद्युतोल्पमयि तयोर्नियतस्तयोर्सप्तान् वसुदेव पुरोगमान् तद्बन्धुन्यनिष्यामि वृष्टिभोजन्तकर्धराम् उपवेशनं च वितरणं स्वविघ्नमुदायचकान्वकम् तद्भ्रातरं देवगञ्चो ये सैन्ये विद्विषो ममः तदसैषामहि पितृभवित्री न स कण्टिका जरासन्धो जरो गुरु विद्वांसो दैतो सखा सम्भरो नरकोपानो मगोगो कृतशौरिरा तैरहं शुभकाखियान् हत्वा भुख्यो महिन्यप एतज्ज्ञानवज्ञाय क्षिप्रा रामकृष्ण अर्वको धनुर्वर्थार्क्यशासो दस्नुं जडपुरस्यम् अकुर्वासु राजन्मनिहितं सिद्ध्य तबो सावध्यमार्जनं सिद्ध्यासंजोषमं कुर्यात् दैवं हि फलासादनं मनोरथान् करोतु ते जय देवहुत्यानाभिजुम्यते शुभकाभ्यां तरप्यतां करुण्यते युवासो येन विशाचा क्रूरो मन्त्रिजं चचाफलं प्रविशेनो गृहं कंसस्तवा क्रूरो समालयम् श्रीमद्भागवतमहापुराण वैयासिकां दशमस्कन्धे अक्रूर संप्रेषणं नाम षोडशोऽध्यायो श्रीमद् राधा गोविंद कृष्ण पितानंद बल हरि बोल हरि बोल। वासान सतिं सज्जायो युवाजो केसीजो कंसप्रधानो पुरमेह्य महाटलेन्द्र विघावो मनोजवा सतावधूत भ्रामी भ्राभिमान संकुलं कुर्वन् नभो देशीतव्यताखिल
तं त्रास्यान्तं भगवन्तं सुगोकुलं तद्धेतिविगुण्डामलम् आत्मानवडो म्रियन्तो गुहिपेशनभ्यजन्मेन्द्रवत् सोतं निशम्यद्भिमुखे मुखे जीव पिबन्नान् ऐषामृदहनं स्वराम भगवान् अपद्भ्यामरविन्दलोचनो दुरास्मा सङ्गवो दुरत्यया तद्वञ्च तमध्वख्याजो रुषा प्रकृतिद्वर्भ्यां परिविध्योपादय सावमज्ञो संसिजो धनु सतातये दथोरचं तार्क्ष्य स्फुटो व्यवस्थिता सो लब्धसंग्रहो पुनरथितो रुषाविरायो केशि तरसा पदन्धरिं स्वपे सुभक्ति भुनत्मुतरं प्रवेशायामासो दथोरगाङ्गिले दत्त्वा निपीतुर्भावानिष्टो अस्पृशन्ते केशिन त अस्पृशो यथा बाहुंसो तद्देहमागतो महात्मानो तथामयो समभिधे उपेक्षितः समिधेन समध्यमानेन सो कृष्णबाहुना निर्धवायु चरणाम्बरविखितं सोऽस्यन्नगात्रा परिवृतलोचनोपाठलिङ्गं विसृजं खितौ व्यसो तद्देयतो प्रगति कपोलामापदद्यत् शोरमागृशो भुजं महाभुज अविस्मित महाजत्न तारसिं विस्मये प्रसूनवर्षैर्विविध देवर्षि रूपसंगम्यो भावत प्रवरो निपो कृष्णमाग्रेसकर्माणां देयिषितर्भासतो कृष्ण कृष्णा प्रेमयात्मञ्जोगेषु जगदीश्वरो वासुदेवाखिलावासो सरतां प्रभुरो भर समात्मा सर्वभूतानां एको ज्योतिरवैषां गुरः गुहाशयो सख्यान् महापुरुष ईश्वर आत्मानाशयं पूर्वं माया स्मृति गुणान् तैर्यं सरिसम्बन्धे श्रीजत्यास्य वशीश्वर सोतं भूधरात्मानां तैचा प्रसलेखसावतीर्णो विनाशाय शैतुनां रखनाश दृष्टाते नीतो ते लीलाकृति ते रसरिषायो समृषा निभारिवं चानुरं वृष्टिकं चैवो मल्लारमन्यसो हस्तकं कंसञ्चो नीरं दृश्यो परमेश्वनीति विभो धन्यतैषासु संचक्र शङ्ख जवनमुरारं नरकेशु पराभिजाता हरणेशु पराजयम् उद्भां वीरकन्यायां वीरशुक्लो सरासुना मृगेशो मोक्षणं पापाद्वारकां जगत्पति सुमन्तकैशवो वरीयनादानं सो भर्जयामृतपुत्रो प्रधानं सो ब्राह्मणेशो सुरामत पौन्द्रकेशो वीरं पश्चात् काशपुरजासो दीवतान् पक्षदन्तेषु निधनं चैद्येशो महाकृतौ जानि सञ्जानि विजानि द्वारकामासनं भवान् कर्ता द्रक्ष्यमानं तायि ज्ञानि कैर्भूर्भुवि अठोते कालरूपेषु क्षपयन् शिवो मुदा अक्षौ हीनीयं निधनं द्रक्ष्यामर्जुन सारथि विशुद्ध विज्ञानमगनं सोऽसं तत्रो समाप्त सर्वार्थमोहवाञ्छितं स्वतीयसा नित्यं नित्यन्यविषमार्जनं गुणप्रसादनं भागवन्तस्तमीमहि तमेश्वरं सर्वज्ञानविनिर्मिता विशेषकल्पयन् क्रियार्थमचन्दमनुष्यविग्रहं नतोऽस्मि गुरुजाजडो विष्णु सततां विशुवासो एवं जरुपतिं कृष्णभावत प्रगुरो मुनि प्रणिपत्याभानुज्ञो तद्दर्शनस्व भवानपि गोविन्दो हत्वा केशिनमाभि पशुनालाय काले त्वितैर्वाहव एकदा ते पशुन्पालयान् गोस्यादिशुन् चक्रूर्नीलायो पीराचुपालनदेशत तत्रासन् करिचिञ्चोरा पालाचु कैचिन्यपो मेषाविताजत्तटिके विजलुकिको भया मयपुत्रो मामायो रोमो गोपाल वेशति मेषयित्वा पुनाजो प्रायच्चोरा ईतो बहु गिरिधर्जां विनिचितो नीतं नीतं आसुरशीलया विजतो द्वारं चतुर्वंशा षड्दिशा तैषो तत्कर्म विज्ञायो कृष्णो शरणदोषतां गोपानयनो जग्राहो भृगो हरिजोषा सोनिजो रूपमास्थाय गेन्द्र सरिसंवदि इच्छन् विमुक्तमात्मन्ना शक्नो ग्रहणातुरो तलं निगृह्यो द्वर्भ्यां पातयित्वा मैथिली पश्यतां जीवितेवानां पशुमारममारयत् गुहापिधानं निर्विद्यो गोपानां निर्दर्शो कृष्णतो स्तूयमानो स्तूरिर्गोपै परिवेशो सुगोकुलम् इति श्रीभागवतमहानुपयासिक्यां दशमस्कन्धे व्योमासुरवधो नामो सप्तत्रिंशोऽध्यायो श्रीमदार्हवं कृष्णपिरानन्द बल हरि बोल हरि बोल।
भगवते वासुदेवास्तापिं सज्जाय वासु अक्रारूपूपिताङ्केषु मधुपुर्जा महामति उषित्वार समास्ताय प्रजो नन्दगोकुलं गच्छन् पथि महाभागो भगवता विलेखिनो भक्तिं परां मानिते ये मुद्दापन्ते किमाश्चर्याद भद्रं ते सुप्तं परमतपो किं पाठमप्ते दत्तं प्रयोजनमास केशवं ममेता दुर्लभम् उत्तमश्लोकवर्षं भीमाय तथा ब्रह्मोक्तं शुद्धजनमया वैभवमध्यासपि सत्यैव दर्शनमूल्यमानो कलानित्या काचित्तरति कचन ममज्जमङ्गलं नष्टं फलवाति मे फलं ब्रयानासु भवत्यो जोगिन्द्रस्य पङ्कजं कंसो महत्याज्याति भूत्यासु देख्यो यज्ञविपरीतो यौनाहरि कृतवतारसु दुरन्तेषु तमो पूर्वेस्मिन् जन्नगुलक्रिया तरसीतं जलभानुसूरैस्यासु दिया मुनिभिः संसारणे गोशरणानुदध्यैषु दद्गोपिकानां कुचकुङ्कुमाङ्गिते दख्यामि तां सूर्यगोपनास्तं स्थितोद्यामालुकं मुखं मुकुन्देषु गुरालकसम्प्रदक्षिणं विसरन्ति तैर्मृगा अपैश्वपि सौन्दर्यं भारावताराय भुवो निजेशया लवानवोज्यो लवानुर्भवितो पलिम्बतो मज्जानो स्यात् कलमञ्जदशा दो इखितमात्मानम् आत्मानं सुन्दतो स्वदेशा सन्ता मद्भाव्रतो सोमायात्मन् यरवीतो सन्देख्यया प्रणायामिखितो निसद्भीयति जैसाखिलामि भोवि सुमङ्गल्या वसो विमृषा गुणकर्मजन्मभिः प्राणन्ति शुद्धन्ति पुनाति जगत्माश्रयस्या सर्वमुक्तमाता नोचावतीर्णा किलो सरदे सुषनातुर्यसु सर्वकृ दशोभि तन्नन् बलो आस्तुरी सर्वकान्ति देवासुषे अमङ्गलम् तन्न सूर्यो नराङ्गतिं गुरुं तैलोक्याकान्तं दिशि मोत्सवं रूपं दरानं श्रियो इषितवारुं दैख्यमानुष विश्वधर्मत अथावरुद्धो शोभतीनां रथा प्रधानशेषनं सुलब्धये दियासुन योगीश्वरदेपेशं ध्रुवं नमस्य अभ्यान्तर सखिं बनोगसा अप्यां हि मूले पतति मे वेन्द्री शरणैः दैष्यामि हस्तपङ्कजं दत्ताभयं कालभूजङ्गरङ्गसा प्रसेदितं शरणैः समर्हयन् दत्तो निरायो कौशिकव्यवसबले तथा जगत्रयायन्तां दद्भाव्यारभजमिषतां प्रदीपस्मृतां सुगन्धिं कासञ्जानुपगत् नो मदिद्यापियामिशोषं कंसैषु दूतो अपृष्टसु विश्वं जो अंतर्बहि चेतसो बीतं क्षतिज्ञो ईशत्यामलिं शिघुषा यत्पङ्कजसंगो मूलं वैतो चन्दरि समीतं समीराद्रक्या दिशा सपद्यमानधनसकीलेषु बोधो मूढं तावती ऊर्जितं सुरित्तमं ज्योतिषामनेन दैवतं दुर्भ्यां परचैत्येभ्यथो माम् आत्मा हितस्वीक्रिय तथैव मन्धन्सो कर्मानुरूपजसि स्थितिः लब्धा संगं व्यक्ताक्तञ्जलि मां वैख्यानुस्मृति धिरुषुभा तरावयं जन्मभीतो मय्यसे नैवातीतो जो दिग्मुग्यो जन्मकृत् मोदेशो गच्छेदैतो श्रुतमो नासिक्रमो देदेशो उपेक्षेयेव तरापि भक्तानुष्ठातै देवद्रुमोदुपासासि अर्थं किञ्चाग्रेषु जामनेषु द्रुतमो स्मरन् परिषद्यो गृहीतमञ्जलो गृहं प्रवेशाप्ता कृतं संकृतो सम्प्रशोकं कृतं सवन्दुभो युवासु इति सञ्चिन्तयन् कृष्णो सफलं दानपि रथेनुकोकुलं प्राप्तो स्वर्गास्ता गिरिनृपः पराणि देशाखिलोकपावनि वीरासुरयुतामले गर्भारो दर्शुरोष्टं केशवं विलिख्य तन्यसुरासाद्ये ददसंहारिविरिञ्चमुद्य प्रम्लोधराकुलाकुला राजथा दबन्द पशुरोमर्षिजितपरिसानुसांसि हो इति देहं भूता ज्ञानार्थो हित्वाडम्बं व्याश्रम संन्यासार्थं हरे लङ्गा दर्शमाशुद्धिभिः दर्शो कृष्ण रामं च व्रजे गोदोहनं गतौ पीडवासा नीलाम्बौ शरणं च जराक्षरौ किशोरौ श्यामलौ श्रीनिकेतौ रजसो श्याम सुमुङ्गौ सुन्दरसरो बललादे विक्रमौ धज वज्राङ्गकुशां भोजचिह्नैतै अङ्घ्रितैर्बलौ शोभयन्तो महात्मानौ सानुग्रहकोशञ्जीयस्मेघ्नौ उदाररुचि व्यक्तिरौ शोभ्यनौ वनमालयो पुण्यगन्धानुलिप्तायो स्नातौ वीरजवाससौ प्रधानपुरुषजाड्यौ जगद्धेतुपसम्मति अवतीर्णो जगत्यार्थे स्वांसेनो बलकेशवौ
ईशो प्रसितराजन् कुर्वन्योपतराभयं यथा मरकतो शैलो रूप्यन्तु करगतिरौ रथात् भवत्कृतासो क्रूरो स्नेबुलोपाटो चरणापास्ते दण्डभद्रामकृष्णयो भगवत दर्शनाल प्रहलाद नलादोपासका व्याकुलितो पुनः उगंथा नाशक्रिनिप भावानुस्ते में विप्रभुरसंगानि पदानि सत्परिपूतेभ्यः कृशोपीतो प्रणतवत्सला शंकर सनत्सो प्रणात मुपसम्य भावना विदपाणना पापी अनेक आसुरो विहम पृथ्वाद स्वातंत्र स्विंगे वेदिशो वरानन वरासन पुण्यो शीर्षि पादो मधुपरका अर्हनाहर निवेद्य पंचाभिधीय संपद्य प्रसन्नवाद्य अन्नं बहुगुणं मीठ्यं प्रसयो हर विभो तस्मै भुक्तवती पृथ्वा रामो परमर्षिभि मुखवासे गन्वैः पीतं विराटुना प्रसूतं नंदो कथं नो निरसन्निभो कंसे जीवती दशरहा समपाला इवारिपाई जो अवधित सो सन संतोषान को संता अशुपन खलो किन्नु सिद्ध तत्करणं भो कुशलं विमिषामहे एतं सुनीता वाचा नंदेनो सुदिदा अक्रूर परिपृष्टेनो जहा बद्ध परिश्रमं जिष्णु पारमात् वैयासिकं दशमस्कन्धे अक्रूरागमनं नामो अष्टविंशत्यायु श्रीमद् राधा गोविंद कृष्ण आनंद बल हरि बोल एकोनचत्वारिंशद्याः श्रीवासो सुखोपविष्टो प्रजान्ते रामकृष्णादिविलेभे मनोहरान् सर्वान् पठिजान् शोचकारः विमलेभ्यं भगवती प्रसन्नानि कीयते श्रुवाराजन्नो वन्दति किञ्चन शान्तनं श्वसानुकृतभावानि विशुद्धो सुजितं कृतं कंसैषो प्रसन् चिकीर्षितं सन् चिकीर्षितं श्रीवन्वासो तारो सौम्यागतो किल्ला स्वातं भद्रमस्तु भो अपि जिज्ञासितो बन्धुर्मारमानो किन्नु नो कुशलं कृष्ण ये रवानि कुलासे कंसे मातुरं नांगो स्वानां न सर्पदाशु च अहो अस्मन् भूरि पितो विनार्दनो तद्धूते पुत्रवसनं तद्धेर्बोद्धुं मनुपयो देशतामदर्शन स्वानं वैद्यं भो सौम्यो काकिरं सञ्जातं वर्णतं दैन्यो तथा गमनकारणं श्रीजुवासो पृष्ठो भवता सर्वं वृणामासो माधवो अभयानुबन्धं सुदिषु वसुदेवाभिरुद्यमम् आद्यसन्दोषु असत्सम्बोधूतं पृष्ठिमेषु जरुतं नारण्ययासुदेश्वरजनगुभे सूताकवशोदिष्टो बलवच्चोदीप्यं प्रविशो नन्दं पीतरं रज्ञादेशं विदधतु गोपान् समारसोऽपि प्रविद्यान् सर्वगुरुषु उपाज्ञान्ते गिरिचादितां सकटानि च दश्यामो श्रीमधुपुरीं दश्यामो निपति रसान् दख्यामि सुमत्पूर्वो जानती जनपदा किल एमयम अघोर्य शब्दो नन्दगोपो स्वकुलं गोप्यासाधु सुधीषु भूपुरमिथिलवृषं रामकृष्णपुरीं नेतु अक्रूरं व्रजमागतं काशीतरकृतजितेनो कृशानामुषस्य संसेर्दुकुलकेश ग्रन्थच्यो कश्चन अन्यासु तरुव्याधाभितेजप्रतिबन्धभ्यानिदं लोकमात्मलोकं गतायिवो स्वरचासा पुरुष शौर्य अनुसार गीते प्रजागीते संस्कृतिविरागीरो समूहस्य गतिं सुरितं चेष्टां स्नेहगन्धानि शोकनां शोकपहानि नर्वाणि रोडाध्यक्षैतांसु चिन्तन्त्यो कुण्डुषु भीता विरकातरस्मेता सङ्गजो पुरुषु रस्वामुखो चुराशया गोप्योषु अहो विराटस्तवो लोकञ्जया संयुज्यमित्राप्रणेनुते हिन तां यथा कृषकटान् विहुन्नैख्यापरसान् विक्रीतं के अर्वगचेषितं यथा सरतं परसयाशीतं कुन्दलावृतं कुन्दवक्त्रं शुकपूलमुन्नसं शोकापनोदिस्मृतसुलेखनरोषि करोषि परोख्यावसाधु चितं पीतम् अक्रूरश्च समख्यायासु नजपति दन्तुरर्षे वटाग्यवत्
जेनैकवेशे अखिलकर्मगोष्ठं ददीयमद्राख्यो वरं अभयं मधुरद्दिश नन्दसूनुगत सौभाग्यसमीक्षितो नो अशोकीरासुरासुतो व्याज्ञानसुरान् व्यान् पतिं सुजात धर्मशून्यवप्रिया सुखं प्रभातारणीयमासु शच्यावभू पुरुजोषिता ध्रुवं जा सम्प्रविष्टेषु मुखं प्रदर्शते पैशाङ्ग्या फलितकल्ताभिसम्भवं तासां मुखपुन्दरसूतिनिर्युचित परमसि मनस्यापि रं पुनर्नो प्रजाठ्यावनग्रह्म्या सलज्जित विभ्रमैर्मम अद्यो ध्रुवं तत्तरिषु तत्र भविष्यति तासां यथार्थं महोत्सवो श्रीरमणं गुणस्वरं तेख्यामि ते दाब्धनि देवकी सुतं मैतर्वास्यान्नाकुरकुरु इत्येतद्वरुणगुरुणो सो अवाधाविषो दुःखदुःखदीन प्रियार्प्रियं नेष्यति परमधन अनद्धधीरेणो समाश्रितो संतमसीनो तरन्ति नर्मदा गोपालो विश्वगृहघितं दैवं प्रतिकूलनीयते निवार्यामो संपेत्यो माधवं किं नो करिसन्कुलवृद्धबान्धवा मुकुन्दसङ्गानि सर्वदेवेन विध्वंसित दीनचेतसां जैस्यानुरागा सुललिता विस्मित बल्गु श्रीलोक्यावलोक परिरम्भा रम्भनरासगोष्ठ्यां नीता स्मो नो खिनविभो खिनदा बीना गोपा कथं स्वीतरेवो तमो तुदन्तं जो अन्धखे ब्रजमानस परितो गोपै ख्यूरनन्द सीतारसत् वेणुं कनयन् स्फीतकैख्यो निरपखेन चित्ता क्षीणोत्याममृतेनु कथं भवेम शुभवासो एवं ब्रुवानो विराटुराभिषा जयता कृष्णविहारविद्रमाभिषिजो लज्जारुदुष्मोदुम्बरं गोविन्दो दामोदरमाधवेति स्त्रीणामेव दामते सविताचार्य कुरुते सा चोदयमासु कृष्णमैत्रादिकोरथं गोपान्तरामनुजन्यज्ञा सगते जतो आदाय गोविन्दं भूरि कस्मान् गोसवां वृषां गोपांशो दैतं कृष्णमनुव्रजां सुजासि प्रचारसं भगवतो कङ्ख्याचोदितास्ते तां सदा तप्यतिर्क्यो सो प्रसादी दुर्तमो सन्तयामासो स्वप्रेमयी वारायसो इति दौत्यके जावल्यकिते कीर्तिर्देवेषु रसेषु अनुप्रार्थयसु लेख्यानि पुल्लखिता तानि रासानि विचो गोविन्दानि विलोक्य अहनि निमृगान्तोऽप्यशिष्टं भवानपि सम्प्रेक्ष्यो रामा रामकुलच्युतो निपुरथेन वायुवेगेनो कालिन्द्या भगवानिशं तथा प्रविश्य पानीयं पीत्वामृतं मणिप्रभं वैख्या मन्दिरपव्रजो रामो रसमाविशत् अक्रूरस्ताग्वामन्तु निवेशिषो रथाश्रितं कालिन्द्या रमागत्योष्णानं बीजिर्वटासरे निमज्जो तस्मिन् शैले जपन् ब्रह्मा सनातनतायुगोदरादिश्च अक्रूरापुरुषो समन्वितौ तौरसो ब्रह्मीहो शूरानार्जुन्विता शिवो सेन्द्रे ज्योनिचमसो व्यवस्थेष्व तत्रापि सा यथा पूर्णमो पुनरेव हि श्यामदर्शनं जन्मे मृषा किं शैलेत्य भूयस्थलमद्राखित् श्रीमानामरिशं सिद्धा चारणगन्धर्वी असुरै नीकटकन्धरै सहस्रशिरसङ्गीतं सहस्राफनमौलिकं नीलाम्बरं विश्वसेनं सिंहैः श्वेतमीभूषितं तैश्वत्सङ्गे घनश्यामं पीतकुजवासं पुरुषं चतुर्भुजं शान्तं पद्मविलक्षणं चारुप्रसन्नवदनं चारुहासनिरीक्षणैः भ्रूसुभ्रूषणं चारुर्कर्णं सुकोलकारणं प्रलम्बक्या प्रलम्ब वीरभुक्तं दुसङ्गाभुश्रं कमुकटं निभाति बलिमत् पल्लवोदयं बृहत्कटिरशोनि करभ्यः करुणं चारुजानजुगलं रुरुरार्जाजुगलसंयुतं तुङ्गफल आरुणखभ्राटधीवृतं नवाङ्गूलमलशैफिलकैशर्पराम्बुजं पदपङ्कजं सुमानबिजारणि निर्घाटकीरकाङ्गुदै कटिसूत्रो ब्रह्मसूत्रो हारणैनुपुरकुण्डलै भ्राजमानं पद्मकरं संयुतकराधरं शिवसुवेख्यं भ्राजकौस्तुभवनमालिनं नन्दनप्रमुखे पार्श्वे सनकादिविश्वरीय ब्रह्मादि ज्योतिरे ज्योतमयि प्रह्लादनारदासु प्रमुखे गतगोतमयि विश्वमानो पृथग्भावै शोभिशिवे स्त्रिया पिशा गिराकान्ता कीर्ति तुष्टि लयोर्जया
विद्यायां विद्या सत्या मायासु निषेवितां विलोक्यो सुकृतं पीतो भक्त्या परमयाजितो हस्यानुरक्तो भावो परिक्लोचना गिरा शंकरया गिरा शतमल्यो सततो ग्राम्यभूषिता पतंजलि पुनः पुनः विष्णु भारमापुरां वैयासिक्यां दशमस्कन्धे अक्रूरप्रदाने एकोनविंशत्यायो श्रीमद्राधागुण कृष्णपितान बल हरि बोल नमो भगवते वासुदेवाय ओम ये अपूर्वाच न तस्यां त्वलिख्याय तुष्यं नारायणं पुरुषमद्यवाक्यं जन्नाभिपादपमृदस्यादेशा दरुदत्तो लोको भूतेऽपि लक्ष्मपवनो खमादिव्यताम् इन्द्रियाणि सर्वप्याठा भुवनेषु सर्वे जहाजवेगेषु भूता नैते स्वरूपं विवाटमजं दास्यादु सज्ञाया अज्ञानुसीनव्यानतरं नोति स्वरूपं त्वां योगिनो जन्त्या महापुरुषमिश्रण सत्यत्या भूरिभूतेषु सरिकेषु सारवो तज्जासु विद्या के त्वां वै वैचानिकार्या जन्ते वैतनिथायो निरूपो निर्निरूपमध्यमा निरूपमदा ये के त्वाखिलकर्माणि संन्यस्यापशोकिलो ज्ञानिनो ज्ञानयज्ञेन वसन्ति ज्ञानविग्रहम् अन्ये संश्रूयमाना विविधेना हते जयन्ति श्रेयमाना वैबुहृदकिन्तरं तामेवाग्रे शिवतेन मार्गेण श्रीरूपिणं बहुहाचार्ये विराग्रहं समुपासते सर्वदेव जयन्ति त्वां सर्वदेव मया जन्तु अन्तेप्या भक्त्या अधियो प्रभ जलराखे प्रवानज्ञा पर्जन्या प्रीतो प्रभु विशन्ति सर्वतो सिन्धुं तद्वत् त्वां गतयोऽन्तक सप्तम रसमो इति भवतो प्रकृतिर्गुणा तेषु हि प्रेता प्रवरा ब्रह्मा सावरादयो दिव्य नमस्ते तैः युक्तस्ते सर्वात्मना सर्वध्यान साक्षिणी गुणप्रवाहावतयो कृत्यो प्रवचा प्रवृत्ते दियनानि शीतर्जगात्मसु अग्निर्मुखं ते अभिनिराकं सूर्यो नभो नाविरसोदिषु श्रुति देवु कंसुलिन्द्राय बाहवो अवर्णवो किहितं प्राणव प्रकल्पितं रोमानि विक्षुण्य शिरोरुहामवापरगानि इति द्रव्या निवेशिनो रात्रिमतो प्रजापतिर्वृष्टियो बृजमानगिरे त्वज्जायात्मनपुरुषा प्रकल्पिता रामा प्रकाशा बहुबीजसङ्कुला तथा जले संयतो जलुकसाम्बरे मशका मनोहरा जाने रूपाणि करणार्थं विरचिते रामशक्लोबिता मुदगोजसा नमो कारणमसाय प्रलय कयन्तु हर्षिषे नमस्तेभ्यं वटुकैतरामिरे गोपालाभीतो नमो मंदारिणे कीर्त्या राम शूकरमूर्ते नमस्ते भूरिसिंहाय धूम साधुलोकव्यापो भावनाय नमस्तेभ्यं क्रांता विगुणासो नमो भृगुनापति जगपालाभिलाषे नमस्ते रघुवंशाय रावणाय अंधकारसो नमस्ते वासुदेवाय नमो संकर्षणाय नमो ज्ञानयुद्धासो रामपति नमः नमो युद्धाय शुद्धाय दैत्यदानपति अमलेशाय ख्याति नमस्ते कल्किरूपिणे भवन जीवरूपायो व्यापति मायानुषायो ब्रह्मति करबद्रो अहंचास्मयापरार्थे जनुराधुनामे सुकल्पेषु मूरो सद्यो प्रभो सद्यो विभो अनित्यानन्दुःखा विपर्याय तमोदण्डादि रामो नोजाने त्वात्मनो प्रियं तथा बुधो जलं हित्वा प्रसन्नं तरुत्तमम् अध्येति मृगसंज्ञानदिव्याध परामुख नोषेतं कृतनिधि कामकृतो मनोरुद्धं प्रोधानिकेभ्यादो तथा सोहं तवंग्राद्यूतो सदं दुरापं तस्मिन् भवतु ईश्वरे पुंसु वेदी संसार गतनाविद सर्वपासनामति स्यात् नमो विज्ञाननात्रायो सर्वभूतख्यासु पुरुषया प्रधानेषु ब्रह्मणि अनन्तशक्तये नमस्ते वासुदेवाय सर्वभूतख्यासु ऋषिकेश नमस्तेभ्यं प्रपन्नं पाहि मां प्रभ इति महात्मावनपयासिक्यां दशमस्कन्धे अक्रूरश्रुति नामो चत्वारिंशोऽध्यायो श्रीमद्राधागुणकृष्णदान बल हरि बोल हरि बोल।
Sri Krishna Govinda Hare Murari He Nath Narayana Vasudeva Sri Krishna Govinda Hare Murari He Nath Narayana Vasudeva Sri Krishna Govinda Hare Murari He Nath Narayana Vasudeva Sri Krishna Govinda Hare Murari He Nath Narayana Vasudeva Sri Krishna Govinda